श्रीगणेशाय नमः। अथ श्रीनारायणकवचम्। राजोवाच यया गुप्तः सहस्राक्षः शवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियम्। भगवस्तन्ममाख्याहि वरमनारायणात्मकम्। यथा तथा इनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वरम सन्नह्योद्भय आगते पादयोर्जानुनोरुर्वोः उदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्याद ओंकारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तम् अङ्गुल्यङ्गुष्ठपरवशु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नम इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतां विद्या तेजस्तपो मूर्तिम् इमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चाप पाशान् दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनोऽव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान् नृसिंहो सुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः सौदंष्टयोन्नीतधरो वराहः रामोद्रिकूटे स्वथ विप्रवासे सलक्ष्मणोऽव्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धनात् सनत्कुमारो वतु कामदेवात् ध्यशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयाद्ऋषभो निर्जितात्मा यज्ञश्च लोकादवताञ्जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कल्किः कलिः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरभ्यात् गोविन्द आसङ्गवमात्तवेणुः नारायणः प्राह्ण उदात्तशक्तिर्मध्यन्दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एको वतु पद्मनाभः
श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान्नलतिग्मनेमि भ्रमत्समन्तात् भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमाशु कक्षं यथा वातसखो हुताशः गदे सनिस्पर्शनविस्फुलिङ्गे निष्पीड्य जितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमथः प्रेतमात्री पिशाच विप्रग्रहघोरदृष्टीन् दरीन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरिर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्यम् ईशप्रयुक्तो मम छिन्धि छिन्धि चक्षूंसि चर्मञ्छतचन्द्रछादय द्विषामघोनां हरपापचक्षुषां यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवन् नामरूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यो येनः श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्च यत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमधः समन्तात् अन्तर्बहिर्भगवान्नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः भगवन्निदमाख्यातं वर्मनारायणात्मकं विजेष्य यस्यञ्जसा येन दंसितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ सौमरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत् सद्यः स विमानो ह्यवाक्षिराः सौवाल्खिल्यवचनात् अस्थिन्यादाय विस्मितः प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात्काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् नारायणाय नमः। अथ श्री शालिग्राम स्तोत्रम्। अस्य श्री शालिग्राम स्तोत्र मंत्रस्य श्री भगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः श्री शालिग्राम स्तोत्र मंत्र जपे विनियोगः। युधिष्ठिर उवाच
श्रीदेवदेव देवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजनविस्तीर्णा महाक्षेत्रवसुन्धरा शालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयोः सङ्गमो यत्र मुक्तिस्तत्र न संशयः शालग्रामशिला यत्र यत्र द्वारावती शिला उभयोः सङ्गमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृतपापानां प्रायश्चित्तं य इच्छति शालग्रामशिलावारि पापहारि नमोऽस्तु ते। अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहम् शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबेन्नित्यं चक्राङ्कितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात् सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारिः प्राप्नोति यज्ञायुतकोटिपुण्यं खण्डिताः स्फुटिता भिन्ना वह्निदग्धास्तथैव च शालग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्कायसम्भवं शीघ्रं नश्यति तत्सर्वं शालग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते वराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं शङ्खचक्रगदाकूर्माः शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलाग्रे तु रणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वैचक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीनृसिंहदेवानां पृथग्वर्णस्तु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्व्याधिर्विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दृष्टं भक्षितव्यं
तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसति सदा शालग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूजयेत् ध्यात्वा पूजितं चापि सर्वदा शालग्रामशिलास्तोत्रं यः पठेच्च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानाम् अगम्यागम्यकोटयः ताः सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात् श्रीशालिग्रामदेवाय नमः। अथ श्री लघु विष्णु सहस्रनाम स्तोत्रम् अलम नाम सहस्रेण केशवोऽर्जुनमब्रवीत् शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः दामोदरो हृषीकेशः पद्मनाभो जनार्दनः विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत् क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम् उद्धृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम् योगमन्त्रः योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलि प्राञ्जलिरानतोऽस्मि श्रीनारायणार्पणमस्तु। अथ श्रीनारायण कवचम् राजोवाच यया गुप्तः सहस्राक्षः शवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्मनारायणात्मकं यथा तथा इनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकर्ण्याशो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वरम सन्नह्योद्भय आगते पादयोर्जानुनोरूर्वोः उदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्याद ओंकारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तम् अङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये अणकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु
मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे नम इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतां विद्यातेजस्तपो मूर्तिम् इमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चाप पाशान् दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनोऽव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान् नृसिंहो सुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः सौदंष्टयोन्नीतधरो वराहः रामोद्रिकूटे स्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धनात् सनत्कुमारो वतु कामदेवात् ध्यशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयाद्ऋषभो निर्जितात्मा यज्ञश्च लोकादवताञ्जनान्तात् बलो गणात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कल्किः कलिः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमात्तवेणुः नारायणः प्राह्ण उदात्तशक्तिर्मध्यन्दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एको वतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान्नलतिग्मनेमि भ्रमत्समन्तात् भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमाशु कक्षं यथावात सखो हुताशः गदे सनिस्पर्शन विस्फुलिङ्गे निष्पीड्य कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमथ प्रेतमात्री पिशाच विप्रग्रहघोरदृष्टीन् दरीन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरिर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्यम् ईशप्रयुक्तो मम छिन्धि छिन्धि चक्षूंसि चर्मञ्छतचन्द्रछादय द्विषामघोनां हरपापचक्षुषां यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवन् नामरूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यो येनः श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम
रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्च यत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुदिक्षूर्ध्वमधः समन्तात् अन्तर्बहिर्भगवान्नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः भगवन्निदमाख्यातं वर्मनारायणात्मकं विजेष्य यस्यञ्जसा येन दंसितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ स मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत् सद्यः स विमानो ह्यवाक्षिराः सौवाल्खिल्यवचनात् अस्थिन्यादाय विस्मितः प्राच्यप्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात्काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् नारायणाय नमः। अथ श्री शालिग्राम स्तोत्रम्। अस्य श्री शालिग्राम स्तोत्र मंत्रस्य श्री भगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः श्री शालग्राम स्तोत्र मंत्र जपे विनियोगः। युधिष्ठिर उवाच श्रीदेवदेव देवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजनविस्तीर्णा महाक्षेत्रवसुन्धरा शालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयोः सङ्गमो यत्र मुक्तिस्तत्र न संशयः शालग्रामशिला यत्र यत्र द्वारावती शिला उभयोः सङ्गमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृतपापानां प्रायश्चित्तं य इच्छति शालग्रामशिलावारि पापहारि नमोऽस्तु ते। अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहम्। शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबेन्नित्यं चक्राङ्कितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति। अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात्। सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारिः
प्राप्नोति यज्ञायुतकोटिपुण्यं खण्डिताः स्फुटिता भिन्ना वह्निदग्धास्तथैव च शालग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्कायसम्भवं शीघ्रं नश्यति तत्सर्वं शालग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते वराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं शङ्खचक्रगदाकूर्माः शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलाग्रे तूरणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीनृसिंहदेवानां पृथग्वर्णस्तु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्व्याधिर्विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसति सदा शालग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितं चापि सर्वदा शालग्रामशिलास्तोत्रं यः पठेच्च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानाम् अगम्यागम्यकोटयः ताः सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात् श्रीशालिग्रामदेवाय नमः। अथ श्री लघु विष्णु सहस्रनाम स्तोत्रम् अलम नाम सहस्रेण केशवोऽर्जुनमब्रवीत् शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः दामोदरो हृषीकेशः पद्मनाभो जनार्दनः विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः
आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत् क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयम् राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम् उद्धृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम् योगमन्त्रः योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलि प्राञ्जलिरानतोऽस्मि श्रीनारायणार्पणमस्तु। अथ श्रीनारायण कवचम् राजोवाच यया गुप्तः सहस्राक्षः शवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियम् भगवस्तन्ममाख्याहि वर्मनारायणात्मकम् यथा तथा इनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकर्ण्याशो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वरम सन्नह्योद्भय आगते पादयोर्जानुनोरूर्वोः उदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्याद ओंकारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तम् अङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये अणकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे नम इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतां विद्यातेजस्तपो मूर्तिम् इमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चाप पाशान् दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनोऽभ्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान् नृसिंहो सुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः सौदंष्टयोन्नीतधरो वराहः रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणोऽव्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धनात् सनत्कुमारो वतु कामदेवात् ध्यशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात्
कूर्मो हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोकादवताञ्जनान्तात् बलो गणात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कल्किः कलिः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरभ्यात् गोविन्द आसङ्गवमात्तवेणुः नारायणः प्राह्ण उदात्तशक्तिर्मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एको वतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान्नलतिग्मनेमि भ्रमत्समन्तात् भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमाशु कक्षं यथावात सखो हुताशः गदे सनिस्पर्शन विस्फुलिङ्गे निष्पीड्य जितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमथः प्रेतमात्री पिशाच विप्रग्रहघोरदृष्टीन् दरीन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरिर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्यम् ईशप्रयुक्तो मम छिन्धि छिन्धि चक्षूंसि चर्मञ्छतचन्द्रछादय द्विषामघोनां हरपापचक्षुषाम् यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवन् नामरूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्च यत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमधः समन्तात् अन्तर्बहिर्भगवान्नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः भगवन्निदमाख्यातं वर्मनारायणात्मकं विजेष्य यस्यञ्जसा येन दंसितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ स मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः
गगनान्यपतत्सद्यः सविमानो ह्यवाक्षिराः सौवाल्खिल्यवचनात् अस्थिन्यादाय विस्मितः प्राच्यप्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात्काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् नारायणाय नमः। अथ श्री शालिग्राम स्तोत्रम्। अस्य श्री शालिग्राम स्तोत्र मंत्रस्य श्री भगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः श्री शालग्राम स्तोत्र मंत्र जपे विनियोगः। युधिष्ठिर उवाच श्रीदेवदेव देवेश देवतार्चनमुत्तमम् तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजनविस्तीर्णा महाक्षेत्रवसुन्धरा शालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयोः सङ्गमो यत्र मुक्तिस्तत्र न संशयः शालग्रामशिला यत्र यत्र द्वारावती शिला उभयोः सङ्गमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृतपापानां प्रायश्चित्तं य इच्छति शालग्रामशिलावारि पापहारि नमोऽस्तु ते। अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहम् शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबेन्नित्यं चक्राङ्कितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात् सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारिः प्राप्नोति यज्ञायुतकोटिपुण्यं खण्डिताः स्फुटिता भिन्ना वह्निदग्धास्तथैव च शालग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्कायसम्भवं शीघ्रं नश्यति तत्सर्वं शालग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते वराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं शङ्खचक्रगदाकूर्माः शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां
वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलाग्रे तोरणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीनृसिंहदेवानां पृथग्वर्णस्तु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्व्याधिर्विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसति सदा शालग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितं चापि सर्वदा शालग्रामशिलास्तोत्रं यः पठेच्च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानाम् अगम्यागम्यकोटयः ताः सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात् श्रीशालिग्रामदेवाय नमः। अथ श्री लघु विष्णु सहस्रनाम स्तोत्रम् अलम नाम सहस्रेण केशवोऽर्जुनमब्रवीत् शृणु मे पार्थनामानि यश्चतुष्यामि सर्वदा केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः दामोदरो हृषीकेशः पद्मनाभो जनार्दनः विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत् क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम् उद्धृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम् योगमन्त्रः योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलि प्राञ्जलिरानतोऽस्मि श्रीनारायणार्पणमस्तु। अथ श्रीनारायण कवचम् राजोवाच यया गुप्तः सहस्राक्षः शवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्मनारायणात्मकं यथा तथा इनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माह तदिहैकमनः शृणु
विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकर्ण्याशो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वरम सन्नह्योद्भय आगते पादयोर्जानुनोरूर्वोः उदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्याद ओंकारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तम् अङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये अणकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे नम इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतां विद्यातेजस्तपो मूर्तिम् इमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चाप पाशान् दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनोऽव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान् नृसिंहो सुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः सौदंष्टयोन्नीतधरो वराहः रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणोऽव्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धनात् सनत्कुमारोऽवतु कामदेवात् ध्यशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयाद्ऋषभो निर्जितात्मा यज्ञश्च लोकादवताञ्जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कल्किः कलिः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरभ्यात् गोविन्द आसङ्गवमात्तवेणुः नारायणः प्राह्ण उदात्तशक्तिर्मध्यन्दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान्नलतिग्मनेमि भ्रमत्समन्तात् भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमाशु कक्षं यथावात सखो हुताशः गदे सनिस्पर्शन विस्फुलिङ्गे निष्पीड्य निष्पीड्य जितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन्
त्वं यातु धानप्रमथ प्रेतमात्री पिशाच विप्रग्रहघोरदृष्टीन् दरीन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरिर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्यम् ईशप्रयुक्तो मम छिन्धि छिन्धि चक्षूंसि चर्मञ्छतचन्द्रछादय द्विषामघोनां हरपापचक्षुषाम् यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवन् नामरूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यो येनः श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्च यत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमधः समन्तात् अन्तर्बहिर्भगवान्नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः भगवन्निदमाख्यातं वर्मनारायणात्मकं विजेष्य यस्यञ्जसा येन दंसितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ स मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत् सद्यः स विमानो ह्यवाक्षिराः सौवाल्खिल्यवचनात् अस्थिन्यादाय विस्मितः प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात्काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् नारायणाय नमः। अथ श्री शालिग्राम स्तोत्रम्। अस्य श्री शालिग्राम स्तोत्र मंत्रस्य श्री भगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः श्री शालिग्राम स्तोत्र मंत्र जपे विनियोगः। युधिष्ठिर उवाच श्रीदेव देव देवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजनविस्तीर्णा महाक्षेत्रवसुन्धरा शालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः शालग्रामशिला यत्र यत्र द्वारावती शिला उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः
आजन्मकृतपापानां प्रायश्चित्तं य इच्छति शालग्रामशिलावारि पापहारि नमोऽस्तु ते अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहम् शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबेन्नित्यं चक्राङ्कितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात् सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारिः प्राप्नोति यज्ञायुतकोटिपुण्यं खण्डिताः स्फुटिता भिन्ना वह्निदग्धास्तथैव च शालग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्कायसम्भवं शीघ्रं नश्यति तत्सर्वं शालग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते वराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं शङ्खचक्रगदाकूर्माः शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलाग्रे तु रणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वैचक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीनृसिंहदेवानां पृथग्वर्णस्तु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्व्याधिर्विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसति सदा शालग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूजयेत् ध्यात्वा पूजितं चापि सर्वदा शालग्रामशिलास्तोत्रं यः पठेच्च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं
विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानाम् अगम्यागम्यकोटयः ताः सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात् श्रीशालिग्रामदेवाय नमः। अथ श्री लघु विष्णु सहस्रनाम स्तोत्रम् अलम नाम सहस्रेण केशवोऽर्जुनमब्रवीत् शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः दामोदरो हृषीकेशः पद्मनाभो जनार्दनः विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत् क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम् उद्धृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम् योगमन्त्रः योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलि प्राञ्जलिरानतोऽस्मि श्रीनारायणार्पणमस्तु।